हरे हो नमः सर्वेभ्यः अद्य विंशत्युत्तर द्विसहस्रतमवर्षस्य एप्रिल मासस्य नवदशे दिनांके गीता प्रवेशस्य प्रथम भागस्य चत्वारिंशत्तम कक्षार्थं सर्वेभ्यः स्वागतम्। अग्रे किञ्चित् गच्छामः। अस्मिन्नेव पाठे अव्ययीभावसमासस्य अपि अध्ययनम् अस्माभिः करिष्यते। अत्र पुनः अव्ययीभावसमासस्य लक्षणं भवति प्रायः पूर्वपदार्थ प्रधानः इति। अत्र प्रसिद्धं उदाहरणं वर्तते एकम्, उपकृष्णम् इति। तत्र विग्रहवाक्यं कृष्णस्य समीपम् इति उपकृष्णम् इति भवति। तत्र पुनः समीपार्थे तत्र उप इति इत्यस्य अव्ययस्य तत्र प्रयोगः कृतः वर्तते, अतः उप इत्यस्य प्रधानत्वं तत्र भवति। अतः उपकृष्णम् इत्यत्र कृष्णं न उदाहरणार्थम् उपकृष्णं गच्छामि, उपकृष्णं वसामि इति वदामश्चेत् कृष्णं न वसामः, परन्तु कृष्णस्य समीपं वसामः इत्येव तत्र अर्थः भवति। अतः उपशब्दस्य एव तत्र प्रधानत्वं भवति इति कारणेन तत्र पूर्वपदार्थप्रधानः भवति। पुनः अत्र प्रायः पूर्वपदार्थप्रधानः इत्यनेन पुनः तत्रापि अपवादाः भवन्ति, परन्तु प्रमुखतया तत्र लक्षणं तु पूर्वपदार्थप्रधानः अव्ययीभावसमासः इति उच्यते। अत्र पुनः कः विशेषः इत्युक्ते, समस्तपदे अव्ययीभावः दृश्यते। यथा पूर्वं तत्र तत्पुरुषे वा द्वन्द्वे वा अनन्तरं बहुरीहौ वा तत्र लिङ्गवचनविभक्तिभेदाः तत्र भवन्ति, तदनुसारं तत्र विभिन्नरूपाणि भवन्ति। परन्तु अत्र अव्ययभावत्वं वर्तते इति कारणेन तत्र एकमेव रूपं भवति, तत्र लिङ्गं न भवति, वचनं न भवति, विभक्तिः न भवति। अतः किं लिङ्गं भवति इति पृच्छामश्चेत् तत्र नपुंसकलिङ्गं भवति सर्वदा। अव्ययीभावसमस्तपदस्य लिङ्गं नपुंसकलिङ्गं भवति, तथैव वचनं तु एकवचनमेव भवति तत्र। अत्रापि यथा समाहारद्वन्द्वस्य नो चेत् समाहारसमस्तपदस्य यथा नपुंसकलिङ्गत्वं तथा एकवचनत्वं भवति, तथैव अत्रापि नपुंसकलिङ्गत्वम् एकवचनत्वं भवति। परन्तु अत्र विभक्तिः न भवति, तत्र समाहारशब्दे विभक्त्यः विभक्तिरूपाणि तत्र भवन्ति, परन्तु अत्र अव्ययभावः इति कारणेन अत्र विभक्तिः न भवति, विभक्तिरूपाणि न भवन्ति, अत्र एकमेव रूपं तत्र वर्तते इति जानीमः। अत्र साक्षात् वयं पुस्तकं प्रति गच्छामः। तत्र अस्मिन् अव्ययभावसमास परिचये तत् उपकृष्णं गोपाः विलसन्ति, सो गोपास् देवर् एक्चुलि नियर् टु द कृष्ण, सो दट्स् अ मीनिङ्ग् हियर्। सो उपकृष्णं तत्र कृष्णस्य समीपम् इति अर्थः भवति। अत्र समीपार्थद्योतने तत्र उप इत्यस्य अव्ययस्य तत्र प्रयोगः कृतः वर्तते, पुनः उप इत्यस्य प्रधानत्वमपि भवति, अतः अव्ययभावसमासः। तथैव छात्रः यथाशक्ति अध्ययनं करोति, पुनः यथाशक्ति तत्रापि यथा अत्र विग्रहवाक्यम् एवं भवति, शक्तिम् अनतिक्रम्य इति तस्य विग्रहवाक्यं, सो वितौट् एक्सीडिङ्ग् द शक्ति अट् द सेम् टैम् द मेक्सिमम् शक्ति वाट् ई केन् पुट्, सो दट् इस् छात्रः यथाशक्ति अध्ययनं करोति मीन्स् द ई डस् द अध्ययनं वित् इस् मोर् maximum power at the same time without exceeding his power, so anatikramya, that's the meaning of that. And similarly vastunam moolyam pratidinam vardhate, punah atra pratidinam is again a avyay bhava samasa tatra vartate, vigraha vakyam evam bhavati dine dine iti, so every day every dinam, that's the meaning, so it's a pratidinam vardhate. पुनः अभ्यागताः अधिमञ्चं विराजन्ते, द विसिटर्स् आर् द अतिथीस् हू केम्, दे एक्चुलि दे आर् आफ् द स्टेज्, सो अधिमञ्चं
विराजन्ते। अधिमञ्चं तत्र विग्रहवाक्यम् एवं भवति मञ्चे इति अधिमञ्चं। सो इन् आन् द मञ्च आर् वेदिकायाम् इति सप्तमी अर्थे भवति तत्र अधिमञ्चम् इत्युक्ते। सो मञ्चे इति अर्थः अभ्यागताः मञ्चे विराजन्ते इत्यस्मिन् स्थाने अधिमञ्चं विराजन्ते इति भवति। अत्र अधिमञ्चम् इति अव्ययसमस्तपदम् अव्ययीभावसमस्तपदं भवति। पुनः वरः अनुरूपां कन्यां परिणयति। सो रूपस्य योग्याम् इति अनुरूपां। सो द वरः अनुरूपां कन्यां परिणयति। सो अत्र एवम् अत्र अनुरूपाम् इति अव्ययीभावसमस्तपदं वर्तते। अत्र सर्वत्र पश्यामश्चेत् उपकृष्णं यथाशक्ति प्रतिदिनम् अधिमञ्चम् अनुरूपाम् अत्र सर्वत्रापि एकवचनमेव वर्तते इति जानीमः। अनन्तरम् एतानि सर्वाणि अव्ययीभावसमासस्य उदाहरणानि। अव्ययीभावसमासे पूर्वपदार्थः प्रधानः। अत्र समस्तपदे पूर्वपदं प्रायः अव्ययमेव भवति। विग्रहवाक्ये तस्य अर्थः निर्दिष्टः भवति। सो आल्वेस् द पूर्वपदं विल् बी द अव्ययम् लैक् उप आर् यथा आर् प्रति आर् अधि आर् अनु। सो दो दे आर् एक्चुली द प्रादिस् बट् स्टिल् दे आर् एक्चुली अव्ययस् अण्ड् यथा इस् एन् अव्ययम् अगेन्। सो इन् अवर् बुक् देर् आर् नाट् मेनी एक्साम्पल्स् वेर् गिवन् फार् द अव्यय भावास्। ओन्ली फ्यू एक्साम्पल्स् दे हेव् गिवन् हियर्। सो लेट् अस् रीड् दम् बट् विल् जस्ट् अण्डर्स्टाण्ड् दिस् इस् वाट् इस् अव्यय भाव फ्रम् दिस् लेसन्। सो अगेन् विभक्ति अर्थे अरौ इति। सो इन् हरि इन् दट् मीनिङ्ग् द अधिहरि दट् समस्तपदं विल् बि यूस्ड्। सो अधिहरि मीन्स् इन् हरि। पुनः आत्मनि इति। सो इन् आत्मा इन् दट् मीनिङ्ग् अध्यात्मम् इति समस्तपदम्। पुनः समीप्यार्थे इत्युक्ते इन् द नियर् बै इन् द मीनिङ्ग् आफ् नियर्नेस्। सो देर् शम्भोः समीपम् उपशम्भु। पुनः उकारान्ते नपुंसकलिङ्गत्वं भवति तत्र। पुनः राधायाः समीपम् उपराधम् अस्तु। सो एवम् अत्र उपशब्दस्य प्रयोगः सामीप्यार्थे भवति। पुनः अर्थाभावार्थे मक्षिकाणाम् अभावः द अभाव आर् द नान् एक्सिस्टेन्स् आफ् द मक्षिका। सो दट् इस् काल्ड् एस् निर्मक्षिकम्। सो निर्मक्षिकं मीन्स् नान् एक्सिस्टेन्स् आफ् द मक्षिकास्। अण्ड् योग्यतार्थे अत्र रूपस्य योग्यम् अनुरूपम् इति भवति। पुनः पदार्थान् अतिवृत्त्यर्थे क्षम्यतां पदार्थानति वृत्त्यर्थे अत्र शक्तिम् अनतिक्रम्य। सो वितौट् एक्सीडिङ्ग् वित् इट्स् मेक्सिमम् पवर् दट्स् काल्ड् यथाशक्ति। पुनः बलम् अनतिक्रम्य पुनः यथा बलम्। सो एवम् उदाहरणानि भवन्ति। सो देर् आर् अगेन् इन् एस्पेशलि इन् द केस् आफ् अव्ययभावसमासस् हियर् दे हेव् कवर्ड् ओन्ली फैव् टैप्स् आर् फैव् मीनिङ्ग्स् इन् विच् द अव्ययभावसमासस् केन् बि सीन्। बट् आक्चुलि देर् आर् 20 प्लस् टैप्स् आफ् अव्ययभाव समस्तपदम्स्। नाट् हाल् आफ् दम् दे हेव् गिवन् हियर् बिकास् not everyone actually can follow will follow the same common pattern or something, but they all vary each other, but there are very very subtle differences between all the types. That's why they are not given, they have not given those all the those all types in the syllabus here. So they have covered only 5 types here, and as part of this GP1 session here we will try to see the examples of all the types just for our knowledge sake. And agre abhyasah vartate, abhyasam samapya agre gachhamah. So can we take 2 abhyasas here and we'll try to frame the samasta padams. So before that, any questions so far? Yeah, I present for question only. Uparaham upaprishnam is ending with makaram, no? Krishnam ragam.
न्यूट्रल जेंडर. सो न्यूट्रल जेंडर विल ऑल्सो है ओकारांत शब्द तरह इकारांत शब्द तरह. शंभु इज न्यूट्रल जेंडर. या उपशंभु शंभु इज द प्रातिपदिक उप प्लस शंभु शंभु इज द प्रातिपदिक. सो उकार विल नेवर बिकम अकार इट जस्ट स्टेज एज उकार शंभु विल बिकम एंड उप कृष्णम कृष्णम एंड रागम बट कृष्णा इज नॉट कृष्ण इज अकार अंत शब्द राइट. सो इट्स कृष्णा इज अकार अंत शब्द सो इट विल बी उप कृष्णम. सो जल शब्द से प्रथमाभक्ति एकवचन रूपम जलम कृष्ण शब्द से प्रथमाभक्ति एकवचन रूपम उपकृष्णम इति भवति. तथैव वस्तु इकारांत नपुंसकलिंग शब्द से प्रथमाभक्ति एकवचन रूपम वस्तु इत्येव भवति. वस्तु नो चेत वस्तम इट नॉट बी मकारांत शब्द इट नॉट बी मकारांत रूपम. No, it's not always that it will end with im. For example, hadi hari, hari is again acts like a ikaranta napumsakalinga shabda here in this case. So hadi hari really like vari shabda. It's not vari. Hari is a pratipadikam. Yeah, hari is a pratipadikam. Similarly, shambhu is a pratipadikam. That's not. Again, same. Shakti is again a pratipadikam there. So not always it will end with it, makara. Yeah, yatha shakti. It is not something that will end with it. Astukya. Very good. Oh, sorry. So let's, there are no other questions, so we'll go to the exercise. Sorry, Mahode, one doubt, can I ask now? This, yeah, this is Pratipadikam, then it will have the same all the Vibhakti, Rupa and the Vachana Rupa. Adi Hari, it will have like normal Vibhakti and See, the Vibhakti forms will not be there because it's Avyaya Bhava. Oh, so the... That's only so one form, Prathamavakti. Okay. So I'm sorry, I'm not getting your question. That's what I wanted. Yes, Samastha Padam is Avyaya. Okay. And the lingam is always the napumsaka lingam and the vachanam is ekavachanam and vibhakti is prathamavibhakti. This will never have other forms in this case. Vikna naam abhavaha. So it will be artha bhavarthe. Nirvikinam. Samichinam. Next is yatha kalam. Yatha kalam will be padhartanati prityarte. So it will be kalaha anatikramya. Kalam anatikramya. Kalam. Kalam anatikramya. Bhagam anatikramya. यथा भागम् समीचीनम् भित्तेः समीपम् उपभित्ति समीचीनम् उपनगरं नगरस्य समीपं सामीप्यर्थे मासे मासे प्रतिमासं मासे मासे प्रतिमासं समीचीनं अग्रे प्रतिराष्ट्रम् एंड प्रतिराष्ट्रं राष्ट्रे राष्ट्रं समीचीनम् अग्रिम अभ्यासः अत्र कानिचन चित्राणि वर्तन्ते मञ्जुषायां प्रदत्तं सम्बद्धं पदं चित्वा यथोदाहरणं समासोल्लेखं कुरुते. So we'll take one samasta padams and we'll see what samasa exists there and we'll try to give the vigraha vakyam and we'll name the samasas. It will be Suryasya Udayaha, the vigraha vakyam for that. Mm-hmm.
गजाननः ओके यू आर गोइंग इन द ऑर्डर ऑफ बिलो ओके फाइन या व्हिच वन महोदय आई विल गो अकॉर्डिंग टू द या या प्लीज व्हाट इज दिस या या प्लीज गो या या फाइन गजाननः इट विल बी गजाननम इव आननम यस्य सः बहुव्रीहिः उपमानपूर्वपदं बहुव्रीः आम् समीचीनम् अग्रे गच्छामः नमस्ते कुक्कुट मयूर्यौ इट् विल् बि कुक्कुटश्च मयूर्य कुक्कुटस्य मयूर्यस्य इति वि इतरेतरद्वन्द्व समीचीनम् अग्रे देन् ओके अहिनकुलम् अहिनकुलं विल् बि समाहारद्वन्द्व अहिश्च नकुलश्च समाहारः इति वि विरोध विरोधार्थ समाहारद्वन्द्वः समीचीनम् अस्तु हरि ओम् महोदय एकः सन्देहः अस्ति कुक्कुटमयूर्यौ अत्र कुक्कुटश्च मयूरी च इति वक्तव्यं वा मयूरीन् खलु द्वितीया भक्तौ अस्ति अतः कुक्कुटश्च मयूरी च इतरेते द्वन्द्वः रैट् अस्तु नेक्स्ट् वन् अग्नि अहिनकुलं दिस् इस् अहि च नकुलश्च दिस् वन् इस् विरोधभावः अत्र समाहारद्वन्द्वः नपुंसकलिङ्गे अस्ति इति कारणात् समाहारद्वन्द्वः पार्वती परमेश्वरौ I should tell third one, na? This one, whatever is related here. So, Narasimha, that one? Naraha? Yes. Simha iva? Upamana Uttarapada Karma Dareha? Hari Om? Samichanam. परन्तु अत्र अग्रे तादृशः विग्रह विग्रहः अपि शक्यते परन्तु आम् अस्तु महोदय इवन् ऐ थाट् लैक् दट् बोत् नरः च सिंहश्च नरसिंह कीदृश कः समासः दट् शुड् बि नरहश्च सिंहश्च न जानामि महोदय वेरियबल् पासिबल् समासास् आर् अवेलेबल् लैक् नरः च सिंहः च देन् अगेन् नरः सिंहः इव दट् इस् वन् अण्ड् सिमिलर्लि there is another bahurihi samasa next to are actually tatpurusha samasa and there is a bahurihi samasa is also available like naraha iva simhaha iva cha akrutihi yasyataha narasimhaha iri again bahurihi astu that will be appropriate writing right sir because that is not given in the book in the book I think it's naraha simhaha iva iti narasimhaha even I thought so sir but actually so, bahurihi is also possible right yeah bahuri looking at the picture we have to yes even I thought so but I could not agree. I could not form the vigraha vakya but I thought I had an I had that idea also it might be bahuri here dhanyawad mahodaya agree next one next one nadya upanadi
नद्याः समीपम् कः समासः इद् आव्ययी भावः समीचीनम् अस्तु नेक्स्ट् वन् कृष्णः अर्जुनः कृष्णः च अर्जुनः च कृष्णार्जुनौ इतरेतरद्वन्द्वः समीचीनम् अग्रे पार्वती परमेश्वरः पार्वती च परमेश्वरः च पार्वती परमेश्वरौ इतरेतरद्वन्द्वः समीचीनम् नेक्स्ट् वन् इस् रामायणकाव्यं दट् इस् कर्मधार्य रामायण इति काव्यं सम्भावनपूर्वपद कर्मधार्य सो अद्यतनसङ्क्षेपः रहस्यमिदमुच्यते इत्यत्र द्वन्द्वसमासस्य कथा तथा अव्ययभावसमासस्य परिचयं वयं प्राप्तवन्तः तत्र अव्ययभावसमासे पञ्चभेदान् वयम् अत्र अस्मिन् पाठे वयं दृष्टवन्तः तथा च अभ्यासञ्च वयं कृतवन्तः पुनः अवशिष्ट अव्ययभावसमासभेदान् वयम् अग्रिम कक्षायां वयं कुर्मः तथा गृहपाठं कृत्वा वयम् अग्रिमकक्षायां वयं भागं गृह्णीमः सो दट्स् आल् फार् टुडे थेङ्क्स् फार् वाचिङ्ग् दिस् वीडियो आन्लैन् let us meet in the next session. If you have any queries or if you want to interact with teachers or students, log in to forum.sanskrit.today and subscribe to this channel sanskrit.today to watch more videos like this and share this video with your friends and interested people or group and make use of the comment section below the video to post any suggestions or feedback about this session or the series and finally like this video. Thank you. Thanks for watching this video online. Let us meet in the next session. Dhanyavadaha.